ॐ इति ज्ञानमात्रेण रोगजीर्णेन निर्जितः कालनिद्रां प्रपन्नोऽस्मि त्राहि मां मधुसूदन न गतिर्विद्यते चान्या त्वमेव शरणं पापापङ्के निमग्नोऽस्मि त्राहि मां मधुसूदन मोहितो मोहजालेन पुत्रदारगृहादिषु प्रश्नया पीड्यमानोऽस्मि त्राहि मां मधुसूदन भक्तिहीनं च दीनं च दुःखशोकातुरं प्रभो अनाश्रयमनार्थं च त्राहि मां मधुसूदन गतागतेन श्रान्तोऽस्मि दीर्घसंसारवर्त्मसु येन भूयो न गच्छामि त्राहि मां मधुसूदन बहवो हि मया दृष्टा क्लेशश्चैव पृथक् पृथक् गर्भवासे महद्दुःखं त्राहि मां मधुसूदन तेन देव प्रपन्नोऽस्मि त्राणार्थं त्वत्परायणः दुःखार्णवत्परित्राणात् त्राहि मां मधुसूदन वाचा यच्च प्रतिज्ञातं कर्मणानुपपादितं तत्पापार्जितमग्नोऽस्मि त्राहि मां मधुसूदन सुकृतं न कृतं किञ्चिद दुष्कृतं च कृतं मया घोरे भवे निमग्नोऽस्मि त्राहि मां मधुसूदन देहान्तरसहस्रेषु चान्योन्यं भ्रामितो ह्यहं तिर्यक्त्वं मानुषत्वं च त्राहि मां मधुसूदन वाचयामि यथोन्मत्तः प्रलपामि तवाग्रतः जरामरणभीतोऽस्मि त्राहि मां मधुसूदन यत्र यत्र च यातोऽस्मि स्त्रीषु वा पुरुषेषु वा तत्र तत्राचला भक्तिस्त्राहि मां मधुसूदन गत्वा गत्वा निवर्तन्ते चन्द्रसूर्यादयो ग्रहाः कदापि न निवर्तन्ते द्वादशाक्षरचिन्तकाः ऊर्ध्वपातालमर्त्येषु व्याप्तलोकजगत्त्रयं द्वादशाक्षरात् परं नास्ति वासुदेवेन भासितं द्वादशाक्षरं महामन्त्रं सर्वकामफलप्रदं गर्भवासनिवासेन सुखेन परिभासितं द्वादशाक्षरं निराहारो यः पठेद् हरिवासरे स गच्छेद् वैष्णवं स्थानं यत्र योगेश्वरो हरिः।